अस्य श्रीकीलकस्तब्धमन्त्रस्य श्रीवरोषि अनुष्टुपछन्द श्रीमहासुरसतीदेवता श्रीजगदम्बाप्रीत्यर्थं सप्तश्रुतिपाठकं कीलकस्तब्ध च विनियोगः। ओं नमः चण्डिकाय। ओं मार्कण्डेयोवाच। ओं विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयहं प्राप्तिनिमित्ताय नमः समाधर्माधारिणे सर्वमितदं विजानीय मन्त्रणामभिकीलकमं सोऽपि क्षेम्यमवाप्नोति सततं जप्यं तत्परः सिद्ध्यन्तु चाटनादिरे वस्तूनि सकलान्यापि एतेन स्तब्धा देवी स्तोत्रं मन्त्रेण सिद्ध्यति भक्तिः न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जप्येन सिद्ध्येदं सर्वमुच्चाटनादिकम् समग्राण्यं सिद्ध्यान्ते लोके संगमिमंहरः कृत्वा निमन्त्रयामासं सर्वमेवंविदं शुभं स्तोत्रा वै चण्डिकायास्तु चाचं गृह्यं चकारस्वः समाप्तेर्नं चं पुण्यस्यं तां जग्थं वर्णिजन्त्रणामं सोऽपेक्षमवाप्नोति सर्वमेवं न संशयं कृष्णायावं ऋतुध्यास्यामं ष्टम्यं वं समहितः ददाति प्रतिगृह्णाति नान्यं तेषां प्रसिद्ध्यते इथ तं रूपेण किलेन महादेवेन किलितं योनिष्फलां विद्यायनं नित्यं जपति सम्पुटं ससिद्ध्यहं सगणः सोऽपि गन्धर्वजयते नरः न चैव्यां पठतस्तस्य भयाद्योऽपि हजायते नापमृत्युवंशं जाति मृतं मोक्षमवलापयतं ज्ञन्तापरभ्यं कुर्वीतं न कुर्वाणं विनिश्यति ततो ज्ञानतैव्यसम्पन्नं विदं परभ्यतिं बुद्धः सौभाग्यादि च चत्रं किञ्चितं दृश्यते ललनाजरे ततः सर्वं तत्प्रसादेन तेन जप्यं विदं शुभः सन्निष्टुं जप्यमानस्मिन् स्तोत्रे सम्पत्तिरुच्चकोः भवत्याभ्यं समग्रापि तताहं परभ्यमेव ततः ऐश्वर्यं जतप्रसादेन सौभाग्यरोग्यसम्पदः शत्रुहानिं परमोख्या श्रूयते शनिकजन्योः चण्डिका हृदयनापि जस्मरति सततनरः हृद्यकाममवाप्नोति हृदि देवीं सदा वसति अग्रातं ब्रह्ममहादेवकृतं कीलकवारणं निष्कीलाञ्चं तथा कृत्वा पठितव्यं समाहितो। जय जय श्री मार्कण्डेय पुराणे देवी महात्म्य पाठं हरिहर ब्रह्मचरित कीलकस्तब्ध। ओम अस्या श्रीदेवी कवचस्य ब्रह्मा ऋषि अनुष्टुपछन्दः चामुण्डा देवता अंगन्यांगशोकतं मातर्बीज दिग्बन्ध देवता स्तोतो श्रीदेवी प्रीत्यर्थी सप्तशती पाठं कवचं जपे विनियोगः।